अथ हरिद्रपूजः अथ तक्षम्बरोक्ष्यामि हरिद्रागत्योत्तम नारदस्य महावाक्यं भरद्वाजवसिष्ठकं देवासुरा तथा रक्ष मनुषा च विशेषिता हरिद्रा न च पैरन्ति रौरवं वसते सदा न च शुक्ला न च कृष्ण कृदा चैव विभाजिता अद्यामेकमापिता वरस्ते गोपौरिता विभ्रावाक्येषु मङ्गल्य यज्ञहोम महाकर्म विवाहे वर्धवन्दयो हरिद्रा न च वैरन्ति सूर्यालोक न गच्छति अयवामित्रवारुण्यम् इति मन्त्रेण हरिदा भवि पूजनम् हरिद्रा न च वैरन्ति उच नीच पुरुश्रिया तस्य देवी महाक्षन्ति पितुपिण्ड न गच्छति प्रथमं शिरोपैरन्ति शिरोमेति मन्त्रेण लेपयेत् द्वितीयं कुमपैरन्ति अयेव इति मन्त्रेण लेपयेत् तृतीयं उरुपैरन्ति ऊर्ध्वमारो इति मन्त्रेण लेपयेत् सिद्धादिनित्यं जनसदा च सुपुत्रलाभं सप्पणाशयेतु